ओम ईदत्वं हविः प्रजननं मे अस्तु दशवीरत्वं सर्वगणत्वं स्वस्ताय आत्मसनि प्रजासनि पशुसनि लोकशन्यभयसनि अग्निः प्रजां बहुलां मे करोतान्यो पयोरेतोऽस्मासु दत्तां कर्पूरगौरं करुणावतारं संसारसारं भजतेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव बन्धुः च जगा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेवा। सानन्दमानन्दवने भजन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। आरार्तिक्यं नमामि प्रणमामि नमस्करोमि। जलेन शीतलीकरणं शीतलेतं जगन्माता शीतलेतं जगत्पिता शीतलेतं जगद्धात्री शीतलायै नमो नमः। देववन्दनं देवादिवन्दनं प्रतिष्ठितपूजित समस्तदेवी देवतादिवन्दनं यजमानस्य कल्याणार्थ आरोग्यता अभिवन्दनम्।